श्री पद्मावती गोदा समेत श्री श्रीनिवास स्वामिनः दिव्यमंगल नीराजन दीपं दर्शयामि गोविंद श्रियः कान्ताय कल्याण निधये निधयेद्धिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मी सविभ्रमालोक शुभ्रो विभ्रमचक्षुषे चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् श्रीवेङ्कटाद्रिशृङ्गाग्रमङ्गलाभरणाङ्घ्रये मङ्गलानां निवासाय श्रीनिवासाय मङ्गलम् सर्वावयव सौन्दर्य संपदा सर्वचेतसां सदा सन्मोहनायास्तु वेङ्कटेशाय मङ्गलम् नित्याय नरवत्याय सत्यानन्दजितात्मने सर्वान्तरात्मने श्रीमद्वेङ्कटेशाय मङ्गलम् स्वतः सर्वविदे सर्वशक्तये सर्वशीषिणे सुलभाय सुशीलाय वेङ्कटेशाय मङ्गलम् परस्मै ब्रह्मणे पूर्णकामाय परमात्मने प्रपन्नपारिजाताय वेङ्कटेशाय मङ्गलम् आकारतत्त्वमश्रान्तमात्मनामनुपश्यताम् अतृप्तामृतरूपाय वेङ्कटेशाय मङ्गलम् प्रायस्वचरणौ पुंसां शरण्यत्वेन पाणिना कृपया दिशते श्रीमद्वेङ्कटेशाय मङ्गलम् दयामृततरङ्गिन्यास्तरङ्गैरतिशीतलैः अपाङ्गैः सिञ्चते विश्वं वेङ्कटेशाय मङ्गलम् षड्भूषाम्बरहेतीनां सुषमावहमूर्तये सर्वार्तिशमनायास्तु वेङ्कटेशाय मङ्गलम् श्रीवैकुण्ठविरक्ताय स्वामि पुष्करणीतटे रमया रममानाय वेङ्कटेशाय मङ्गलम् मङ्गलाशासनपरैः मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलं नीराजनं समर्पयामि गोविन्द गोविन्द श्री श्रीनिवास गोविन्द।